ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं
मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्त
भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण
श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं
वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं
गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं
शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम्
ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं
मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान्
विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं
श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं
श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं
गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं
गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्धूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं
शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम्
ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं मोदकप्रियमूर्तिमान् विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्णं श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभां सुमङ्गलं
मोदकप्रिय मूर्तिमान विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम् ॐ सिन्दूराभं सुमङ्गलं मोदकप्रिय मूर्तिमान विघ्नराजां नमस्यामि भक्तानां भयप्रदं श्वेताम्बरं श्वेतवर्ण श्वेतपुष्पोपशोभितं श्वेतार्कमालाभूषं तं वन्दे लोकगुरुं गणं गणनाथं नमस्यामि सर्वकार्यफलप्रदं शत्रुनाशकरं देवं मोदकप्रियं नन्दनम्